श्री गणेश नामाष्टक स्तोत्रम् श्री कृष्ण उवाच श्रृणु देवी महाभागे वेदोक्तं वचनं मम यच्छ्रुत्वा हर्षिता नूनं भविष्यसि न संशयः विनायकस्ते तनयो महात्मा महतां महान् यं कामः क्रोध उद्वेगो भयं नाविशते कदा वेदस्मृतिपुराणेषु संहितासु च भामिनी नामान्यस्योपदिष्टानि सुपुण्यानि महात्मभिः यानि तानि प्रवक्ष्यामि निखिलाघहराणि च प्रमथानां गणायै च नानारूपा महाबलाः तेषामीशस्त्वयं यस्माद् गणेशस्तेन कीर्तितः गणेशः भूतानि च भविष्याणि वर्तमानानि यानि च ब्रह्माण्डान्यखिलान्येव यस्मिन् लम्बोदरः सतु लम्बोदरः यः शिरो देवयोगेन छिन्नं संयोजितं पुनः गजस्य शिरसा देवी तेन प्रोक्तो गजाननः गजानन चतुर्थ्यामुदितश्चन्द्रो दर्भिणा सप्त आतुरः अनेन विधृतो भाले भालचन्द्रस्ततः स्मृतः ततो भवत् भालचन्द्रः सप्तः पुरा सप्तभिस्तु मुनिभिः संक्षयं गतः जातवेदादीपितो बुद्ध्येनासौ शूर्पकर्णकः शूर्पकर्णः पुरा देवा सुरे युद्धे पूजितो दिविषद्गणैः विघ्नं निवारयामास विघ्ननाशस्ततः स्मृतः विघ्ननाशः अध्यायं देवि रामेण कुठारेण निपात्य च दशनं दैवतो भद्रे एकदन्तः कृतो मुना एकदन्तः भविष्यत्यथ पर्याये ब्रह्मणो हरवल्लभः वक्री भविष्यत्तुण्डत्वाद् वक्रतुण्डः स्मृतो बुधैः वक्रतुण्ड एवं तवास्य पुत्रस्य सन्ति नामानि पार्वती स्मरणात् पापहारिणी त्रिकालानुगतान्यपि अस्मात्रयोदशी कल्पात् पूर्वस्मिन् दशमी भवे मयास्मै तु वरो दत्तः सर्गदेवाग्रपूजने जातकर्मादिसंस्कारे गर्भाधानादिकेऽपि च यात्रायां च वणिज्यादौ युद्धे देवार्चने शुभे संकष्टे काम्यसिद्ध्यर्थं पूजयेद्यो गजाननं तस्य सर्वाणि कार्याणि सिद्ध्यन्त्येव न संशयः श्री ब्रह्माण्ड महापुराणे वायु प्रोक्ते मध्यभागे तृतीय उपोद्धात पादे भार्गव चरिते द्विचत्वारिंशत्तमोऽध्यायान्तर्गतं श्रीकृष्ण प्रोक्तं श्रीगणेशनामाष्टकस्तोत्रम् ॐ श्रीगणेशाय नमः। आप सभी अपने जन्म कुंडली निर्माण और विश्लेषण हस्तरेखा वास्तुशास्त्र यज्ञ शांति पाठ आदि किसी भी प्रकार की पूजा पाठ जैसे काल सर्प दोष निवारण महामृत्युंजय जाप करवाने के लिए हमसे संपर्क कर सकते हैं। हमारा संपर्क सूत्र है 8445108265।